श्रीमहेश्वर पंचरत्नस्तोत्रम् प्रातः स्मरामि परमेश्वरवक्त्रपद्मं फालाक्षिकेलपरिशोभितपञ्चबाणं भस्मात्रिपुण्डरचितं फणिकुण्डलाढ्यं कुन्देन्दुचन्दनसुधारसमन्दहासं प्रातर्भजामि परमेश्वरबाहुदण्डान् खट्वाङ्गशूलहरिणाहि पिनाकयुक्तान् गौरीकपोलकुचरञ्चितपत्ररेखान् सौवर्णकङ्कणमणिद्युतिभासमानान् प्रातर्नमामि परमेश्वरपादपद्यं पद्मोद्भवामरमुनीन्द्रमनोनिवासं पद्माक्षनेत्रसरसीरुहपूजनीयं पद्माङ्कुशध्वजसरोरुहलाच्छनाढ्यं प्रातः स्मरामि परमेश्वरपूज्यमूर्तिं कर्पूरकुन्दधवलं गजचर्मचेलं गङ्गाधरं धनकपर्दिविभासमानं कत्यायनीतनुविभूषितवामभागं प्रातः स्मरामि परमेश्वरपुण्यनाम श्रेयः पदं सकलदुःखविनाशहेतुं संसारतापशमनं कलिकल्मषघ्नं गोकोटिदानफलदं स्मरणेन पुंसां श्रीपञ्चरत्नानि महेश्वरस्य भक्त्या पठेद्यः प्रयतः प्रभाते आयुस्मरारोग्यमनेकभोगान् प्राप्नोति कैवल्यपदं दुरापम् प्रातः स्मरामि परमेश्वरवक्त्रपद्मं फालाक्षिकेलपरिशोभितपञ्चबाणं भस्मात्रिपुण्डरचितं फणिकुण्डलाढ्यं कुन्देन्दुचन्दनसुधारसमन्दहासं प्रातर्भजामि परमेश्वरबाहुदण्डान् खट्वाङ्गशूलहरिणाहि पिनाकयुक्तान् गौरीकपोलकुचरञ्चितपत्ररेखान् सौवर्णकङ्कणमणिद्युतिभासमानान् प्रातर्नमामि परमेश्वरपादपद्यं पद्मोद्भवामरमुनीन्द्रमनोनिवासं पद्माक्षनेत्रसरसीरुहपूजनीयं पद्माङ्कुशध्वजसरोरुहलाच्छनाढ्यं प्रातः स्मरामि परमेश्वरपूज्यमूर्तिं कर्पूरकुन्दधवलं गजचर्मचेलं गङ्गाधरं धनकपर्दिविभासमानं कत्यायनीतनुविभूषितवामभागं प्रातः स्मरामि परमेश्वरपुण्यनाम श्रेयः पदं सकलदुःखविनाशहेतुं संसारतापशमनं कलिकल्मषघ्नं गोकोटिदानफलदं स्मरणेन पुंसां श्रीपञ्चरत्नानि महेश्वरस्य भक्त्या पठेद्यः प्रयतः प्रभाते आयुस्मरारोग्यमनेकभोगान् प्राप्नोति कैवल्यपदं दुरापम् प्रातः स्मरामि परमेश्वरवक्त्रपद्मं फालाक्षिकेलपरिशोभितपञ्चबाणं भस्मात्रिपुण्डरचितं फणिकुण्डलाढ्यं कुन्देन्दुचन्दनसुधारसमन्दहासं प्रातर्भजामि परमेश्वरबाहुदण्डान् खट्वाङ्गशूलहरिणाहि पिनाकयुक्तान् गौरीकपोलकुचरञ्चितपत्ररेखान् सौवर्णकङ्कणमणिद्युतिभासमानान् प्रातर्नमामि परमेश्वरपादपद्यं पद्मोद्भवामरमुनीन्द्रमनोनिवासं पद्माक्षनेत्रसरसीरुहपूजनीयं पद्माङ्कुशध्वजसरोरुहलाच्छनाढ्यं प्रातः स्मरामि परमेश्वरपूज्यमूर्तिं कर्पूरकुन्दधवलं गजचर्मचेलं
गंगाधरं धनकपर्दि भासमानं कात्यायनी तन्विभूषितवामभागम् प्रातः स्मरामि परमेश्वर पुण्यनाम श्रेयः पदं सकलदुःखविनाशहेतुं संसारतापशमनं कलिकल्मषघ्नं गोकोटिदानफलदं स्मरणेन पुंसाम् श्रीपञ्चरत्नानि महेश्वरस्य भक्त्या पठेद्यः प्रयतः प्रभाते आयुस्मरारोग्यमनेकभोगान् प्राप्नोति कैवल्यपदं दुरापम् प्रातः स्मरामि परमेश्वरवक्त्रपद्मं फालाक्षिकेलपरिशोभितपञ्चबाणं भस्मात्रिपुण्डरचितं फणिकुण्डलाढ्यं कुन्देन्दुचन्दनसुधारसमन्दहासं प्रातर्भजामि परमेश्वरबाहुदण्डान् खट्वाङ्गशूलहरिणाहि पिनाकयुक्तान् गौरीकपोलकुचरञ्चितपत्ररेखान् सौवर्णकङ्कणमणिद्युतिभासमानान् प्रातर्नमामि परमेश्वरपादपद्यं पद्मोद्भवामरमुनीन्द्रमनोनिवासं पद्माक्षनेत्रसरसीरुहपूजनीयं पद्माङ्कुशध्वजसरोरुहलाच्छनाढ्यं प्रातः स्मरामि परमेश्वरपूज्यमूर्तिं कर्पूरकुन्दधवलं गजचर्मचेलं गङ्गाधरं धनकपर्दि भासमानं कात्यायनी तन्विभूषितवामभागम् प्रातः स्मरामि परमेश्वर पुण्यनाम श्रेयः पदं सकलदुःखविनाशहेतुं संसारतापशमनं कलिकल्मषघ्नं गोकोटिदानफलदं स्मरणेन पुंसाम् श्रीपञ्चरत्नानि महेश्वरस्य भक्त्या पठेद्यः प्रयतः प्रभाते आयुस्मरारोग्यमनेकभोगान् प्राप्नोति कैवल्यपदं दुरापम् प्रातः स्मरामि परमेश्वरवक्त्रपद्मं फालाक्षिकेलपरिशोभितपञ्चबाणं भस्मात्रिपुण्डरचितं फणिकुण्डलाढ्यं कुन्देन्दुचन्दनसुधारसमन्दहासं प्रातर्भजामि परमेश्वरबाहुदण्डान् खट्वाङ्गशूलहरिणाहि पिनाकयुक्तान् गौरीकपोलकुचरञ्चितपत्ररेखान् सौवर्णकङ्कणमणिद्युतिभासमानान् प्रातर्नमामि परमेश्वरपादपद्यं पद्मोद्भवामरमुनीन्द्रमनोनिवासं पद्माक्षनेत्रसरसीरुहपूजनीयं पद्माङ्कुशध्वजसरोरुहलाच्छनाढ्यं प्रातः स्मरामि परमेश्वरपूज्यमूर्तिं कर्पूरकुन्दधवलं गजचर्मचेलं गङ्गाधरं धनकपर्दि भासमानं कात्यायनी तन्विभूषितवामभागम् प्रातः स्मरामि परमेश्वर पुण्यनाम श्रेयः पदं सकलदुःखविनाशहेतुं संसारतापशमनं कलिकल्मषघ्नं गोकोटिदानफलदं स्मरणेन पुंसाम् श्रीपञ्चरत्नानि महेश्वरस्य भक्त्या पठेद्यः प्रयतः प्रभाते आयुस्मरारोग्यमनेकभोगान् प्राप्नोति कैवल्यपदं दुरापम् प्रातः स्मरामि परमेश्वरवक्त्रपद्मं फालाक्षिकेलपरिशोभितपञ्चबाणं भस्मात्रिपुण्डरचितं फणिकुण्डलाढ्यं कुन्देन्दुचन्दनसुधारसमन्दहासं प्रातर्भजामि परमेश्वरबाहुदण्डान् खट्वाङ्गशूलहरिणाहि पिनाकयुक्तान्
गौरीकपोलकुचरञ्चितपत्ररेखान् सौवर्णकङ्कणमणिद्युतिभासमानान् प्रातर्नमामि परमेश्वरपादपद्यम् पद्मोद्भवामरमुनीन्द्रमनोनिवासम् पद्माक्षनेत्रसरसीरुहपूजनीयम् पद्माङ्कुशध्वजसरोरुहलाच्छनाढ्यम् प्रातः स्मरामि परमेश्वरपूज्यमूर्तिम् कर्पूरकुन्दधवलं गजचर्मचेलं गङ्गाधरं धनकपर्दिविभासमानं कत्यायनी तन्विभूषितवामभागम् प्रातः स्मरामि परमेश्वरपुण्यनाम श्रेयः पदं सकलदुःखविनाशहेतुं संसारतापशमनं कलिकल्मषघ्नं गोकोटिदानफलदं स्मरणेन पुंसाम् श्रीपञ्चरत्नानि महेश्वरस्य भक्त्या पठेद्यः प्रयतः प्रभाते आयुस्मरारोग्यमनेकभोगान् प्राप्नोति कैवल्यपदं दुरापम् प्रातः स्मरामि परमेश्वरवक्त्रपद्मं फालाक्षिकेलपरिशोभितपञ्चबाणं भस्मात्रिपुण्डरचितं फणिकुण्डलाढ्यं कुन्देन्दुचन्दनसुधारसमन्दहासं प्रातर्भजामि परमेश्वरबाहुदण्डान् खट्वाङ्गशूलहरिणाहि पिनाकयुक्तान् गौरीकपोलकुचरञ्चितपत्ररेखान् सौवर्णकङ्कणमणिद्युतिभासमानान् प्रातर्नमामि परमेश्वरपादपद्यम् पद्मोद्भवामरमुनीन्द्रमनोनिवासम् पद्माक्षनेत्रसरसीरुहपूजनीयम् पद्माङ्कुशध्वजसरोरुहलाच्छनाढ्यम् प्रातः स्मरामि परमेश्वरपूज्यमूर्तिम् कर्पूरकुन्दधवलं गजचर्मचेलं गङ्गाधरं धनकपर्दिविभासमानं कत्यायनी तन्विभूषितवामभागम् प्रातः स्मरामि परमेश्वरपुण्यनाम श्रेयः पदं सकलदुःखविनाशहेतुं संसारतापशमनं कलिकल्मषघ्नं गोकोटिदानफलदं स्मरणेन पुंसाम् श्रीपञ्चरत्नानि महेश्वरस्य भक्त्या पठेद्यः प्रयतः प्रभाते आयुस्मरारोग्यमनेकभोगान् प्राप्नोति कैवल्यपदं दुरापम् प्रातः स्मरामि परमेश्वरवक्त्रपद्मं फालाक्षिकेलपरिशोभितपञ्चबाणं भस्मात्रिपुण्डरचितं फणिकुण्डलाढ्यं कुन्देन्दुचन्दनसुधारसमन्दहासं प्रातर्भजामि परमेश्वरबाहुदण्डान् खट्वाङ्गशूलहरिणाहि पिनाकयुक्तान् गौरीकपोलकुचरञ्चितपत्ररेखान् सौवर्णकङ्कणमणिद्युतिभासमानान् प्रातर्नमामि परमेश्वरपादपद्यम् पद्मोद्भवामरमुनीन्द्रमनोनिवासम् पद्माक्षनेत्रसरसीरुहपूजनीयम् पद्माङ्कुशध्वजसरोरुहलाच्छनाढ्यम् प्रातः स्मरामि परमेश्वरपूज्यमूर्तिम् कर्पूरकुन्दधवलं गजचर्मचेलं गङ्गाधरं धनकपर्दिविभासमानं कत्यायनी तन्विभूषितवामभागम् प्रातः स्मरामि परमेश्वरपुण्यनाम श्रेयः पदं सकलदुःखविनाशहेतुं संसारतापशमनं कलिकल्मषघ्नं गोकोटिदानफलदं स्मरणेन पुंसाम् श्रीपञ्चरत्नानि महेश्वरस्य भक्त्या पठेद्यः प्रयतः प्रभाते
आयुस्मरारोग्यमनेकभोगान् प्राप्नोति कैवल्यपदं दुरापम् प्रातः स्मरामि परमेश्वरवक्त्रपद्मं फालाक्षिकेलपरिशोभितपञ्चबाणं भस्मात्रिपुण्डरचितं फणिकुण्डलाढ्यं कुन्देन्दुचन्दनसुधारसमन्दहासम् प्रातर्भजामि परमेश्वरबाहुदण्डान् खट्वाङ्गशूलहरिणाहि पिनाकयुक्तान् गौरीकपोलकुचरञ्चितपत्ररेखान् सौवर्णकङ्कणमणिद्युतिभासमानान् प्रातर्नमामि परमेश्वरपादपद्यं पद्मोद्भवामरमुनीन्द्रमनोनिवासम् पद्माक्षनेत्रसरसीरुहपूजनीयं पद्माङ्कुशध्वजसरोरुहलाच्छनाढ्यं प्रातः स्मरामि परमेश्वरपूज्यमूर्तिं कर्पूरकुन्दधवलं गजचर्मचेलं गङ्गाधरं धनकपर्दिविभासमानं कत्यायनी तन्विभूषितवामभागम् प्रातः स्मरामि परमेश्वरपुण्यनाम श्रेयः पदं सकलदुःखविनाशहेतुं संसारतापशमनं कलिकल्मषघ्नं गोकोटिदानफलदं स्मरणेन पुंसाम् श्रीपञ्चरत्नानि महेश्वरस्य भक्त्या पठेद्यः प्रयतः प्रभाते आयुस्मरारोग्यमनेकभोगान् प्राप्नोति कैवल्यपदं दुरापम् प्रातः स्मरामि परमेश्वरवक्त्रपद्मं फालाक्षिकेलपरिशोभितपञ्चबाणं भस्मात्रिपुण्डरचितं फणिकुण्डलाढ्यं कुन्देन्दुचन्दनसुधारसमन्दहासम् प्रातर्भजामि परमेश्वरबाहुदण्डान् खट्वाङ्गशूलहरिणाहि पिनाकयुक्तान् गौरीकपोलकुचरञ्चितपत्ररेखान् सौवर्णकङ्कणमणिद्युतिभासमानान् प्रातर्नमामि परमेश्वरपादपद्यं पद्मोद्भवामरमुनीन्द्रमनोनिवासम् पद्माक्षनेत्रसरसीरुहपूजनीयं पद्माङ्कुशध्वजसरोरुहलाच्छनाढ्यं प्रातः स्मरामि परमेश्वरपूज्यमूर्तिं कर्पूरकुन्दधवलं गजचर्मचेलं गङ्गाधरं धनकपर्दिविभासमानं कत्यायनी तन्विभूषितवामभागम् प्रातः स्मरामि परमेश्वरपुण्यनाम श्रेयः पदं सकलदुःखविनाशहेतुं संसारतापशमनं कलिकल्मषघ्नं गोकोटिदानफलदं स्मरणेन पुंसाम् श्रीपञ्चरत्नानि महेश्वरस्य भक्त्या पठेद्यः प्रयतः प्रभाते आयुस्मरारोग्यमनेकभोगान् प्राप्नोति कैवल्यपदं दुरापम् प्रातः स्मरामि परमेश्वरवक्त्रपद्मं फालाक्षिकेलपरिशोभितपञ्चबाणं भस्मात्रिपुण्डरचितं फणिकुण्डलाढ्यं कुन्देन्दुचन्दनसुधारसमन्दहासम् प्रातर्भजामि परमेश्वरबाहुदण्डान् खट्वाङ्गशूलहरिणाहि पिनाकयुक्तान् गौरीकपोलकुचरञ्चितपत्ररेखान् सौवर्णकङ्कणमणिद्युतिभासमानान् प्रातर्नमामि परमेश्वरपादपद्यं पद्मोद्भवामरमुनीन्द्रमनोनिवासम् पद्माक्षनेत्रसरसीरुहपूजनीयं पद्माङ्कुशध्वजसरोरुहलाच्छनाढ्यं प्रातः स्मरामि परमेश्वरपूज्यमूर्तिं
कर्पूरकुन्दधवलं गजचर्मचेलं गङ्गाधरं धनकपर्दिविभासमानं कात्यायनी तन्विभूषितवामभागम् प्रातः स्मरामि परमेश्वरपुण्यनाम श्रेयः पदं सकलदुःखविनाशहेतुं संसारतापशमनं कलिकल्मषघ्नं गोकोटिदानफलदं स्मरणेन पुंसाम् श्रीपञ्चरत्नानि महेश्वरस्य भक्त्या पठेद्यः प्रयतः प्रभाते आयुस्मरारोग्यमनेकभोगान् प्राप्नोति कैवल्यपदं दुरापम्।